उदये ब्रह्मस्वरूपोऽयं मध्याह्ने तु महेश्वरः अस्तमाने स्वयं विष्णुः त्रयीमूर्तिदिवाकरः कुङ्कुमाङ्कितवर्णाय कुन्देन्दुधवलाय च विष्णुवाहनमस्तुभ्यं पक्षिराजाय ते नमः कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलं कश्यपपुत्रैर्भरद्वाजः विश्वामित्रोऽथ गौतमः जमदग्निर्वसिष्ठश्च सप्तैते षयः काले वर्षतु पर्जन्यः पृथिवी सस्यशालिनी देशोऽयं शोभरहितः सज्जना सन्तु निर्भयाः काव्यशास्त्रविनोदेन कालो गजगतिनीमतां व्यसनेन तु मूर्खाणां निद्रया कलहेन वा कपिलां दर्पणं भानुं भाग्यवन्तं च भूपतिम् आचार्यं अन्नदातारं प्रातः पश्येत्पतिव्रताम् गंगे च यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु जटाधरं पाण्डुरङ्गं शूलहस्त्रं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयमहं भजे जननी जन्मभूमिश्च स्वर्गादपि गरीयसी तस्माद् विद्वान् जन्मभुवं मातरं पालयेत् सदा।